ओम श्री धर्मेश्वर स्वामी देवता प्रीत्यर्थम रुद्राभिषेक जपे विनियोगः। ओम आपाताल नभस्थलांत भुवन ब्रह्मांडमाविस्फुर ज्योतिः स्फाटिकलिंगमौलि विलसत्पूर्णेन्दुवान्तामृतैः वस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकान् जपन् ध्यायेत् दीप्सितसिद्धये द्रौपदं विप्रोऽभिषिञ्चे शिवम्। ब्रह्माण्डव्याप्तदेहावसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कपर्दाः कलितशशिकलाश्चण्डकोदण्डहस्ताः रक्षा रुद्राक्षभूषाः प्रणतभयहरशाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवा प्रयच्छन्तु सौख्यम्। भवेनातिभवे भवस्व मां भवो भवाय नमः। ओम वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। शरव्याय तवतया नो रुद्रमृडय याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषं गिरिशन्तहस्ते विभर्षस्तवे शिवां गिरित्रतां कुरु माहिगंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्चावदामसि यथा नः सर्वविज्जगत यक्ष्मकं सुमना असत् अध्यवोचतधिभक्ता प्रथमो दैव्योऽभिषक् अहीगश्च सर्वान् जम्बयन् सर्वाश्च यातु धान्यः असौ व्यस्ताम्रो अरुण उत बभ्रस्व मङ्गलः ये चेमागं रुद्रा अभितो दिक्षुषिता सहस्रशो वैशाखं भेडयीमहे असव्यो वसर्पति नीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नुदहार्यः उदैनं विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अतो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः। प्रमुञ्च धन्वनस्त्वमुभयोराग्नियोज्याम् याश्च ते हस्तैषवः पराता भगवो वपा अवतत्य धनुस्त्वगं सहस्राक्षशतेषु ते निशीर्य शल्यानां मुखा शिवो नः सुमना भव वेज्यं धनुःकपत्तिनो विशल्यो बाणवागं कुता अनेशन्यस्तेषव आपुरस्य निषङ्गतिः याते हेतिर्मे दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधाय नातताय विष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान्नक्तो विश्वतः अतो यैषुतिस्तवारे अस्मन्निदेहितम् शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो वैकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्रिशीमते पतीनां पतये नमो नमो बभ्रुषाय दिव्यादिनां पतये नमो नमो हरिकेशयोपवीतिने पुष्टानां पतये नमो नमो भवत्यये जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वायुस्कृताय औषधीनां पतये नमो नमो उच्चैर्घोषाय क्रन्दयते पतीनां पतये नमो नमः कृष्णवीताय धावते सुत्वानां पतये नमः। नमो नमो यज्मेद्यो तन्मा बिभ्यश्च वो नमो नमः आत्मनेभ्यः प्रतिदानेभ्यश्च नमो नमः
सद्यो विश्रुतभ्यश्च वो नमो नमो अस्यभ्यो विद्यश्च वो नमो नमो आसीनेभ्यश्च नमो नमः स्वपद्यो जाग्रद्यश्च वो नमो नमस्तिष्ठभ्यो धावद्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्यादिनीभ्यो विविद्यन्तीभ्यश्च वो नमो नमो गणाग्निमतीभ्यश्च नमो नमो नमोभ्यो कृत्सपतिभ्यश्च नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महभ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानीभ्यश्च वो नमो नमः रथभ्यः सङ्गृहीतभ्यश्च वो नमो नमः स्तक्षभ्यो रथकारेभ्यश्च नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च नमो नमो इषुकृत्योदन्नकृत्यश्च वो नमो नमो मुखयुभ्यश्च वो नमो नमः श्वभ्यश्च वो नमः नमो भवाय च नमराय च नमः श्रवाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शततन्वने च नमो गिरिशाय च विविष्टाय च नमो मीशिष्टमाय चेशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्र्याय च शेव्याय च नमः ऊर्ध्याय तावदन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भ्याय च नमो जगन्याय च बुद्धियाय च नमः स्वाभ्याय च प्रतिसर्याय च नमो याम्याय च ज्ञेयाय च नमः उन्मत्याय च नमः कल्याय च नमः शोक्याय च तावदन्याय च नमो वन्याय च कक्ष्याय च नमो शवाय च प्रतिशराय च नमः आशुतेनाय च आशुरताय च नमः शूराय च विन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च नमो दृष्टमे च प्रमिताय च नमो दोषाय च प्रहिताय च नमो निषङ्गिणे चेशुमते च नमः तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्वत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोद्याय च सरस्याय च नमो नाद्याय च वैशम्पाय च नमः गोप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च पथ्याय च नमो वाद्याय च रेश्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः साम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो मन्त्रे च नीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च नमो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेत्याय च कोल्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय च उत्तरणाय च आकार्याय च रज्याय च नमो शिष्टाय च धेन्याय च नमः सिगत्याय च प्रवाह्याय च नमो ऐर्याय च प्रपत्ताय च नमः किगुंसवाय च नमः क्षयाय च नमः कपर्दिने च पुलस्ताय च नमो गोच्याय च नमः गच्छाय च नमः स्वल्प्याय च गेयाय च नमः काट्याय च गह्वरेश्वाय च नमो रथव्याय च निवेश्वाय च नमः भागुंसव्याय च रजस्याय च नमो शुष्ट्याय च हरित्याय च नमो लोभ्याय च लभ्याय च नमः कूर्मन्याय च न्याय च नमः पर्ण्याय च पर्णशद्राय च नमो पुराणाय च विघ्नते च नमः
आकीदते च प्रकीदते च नमो वः गिरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वन्तेभ्यो नम आनिर्हतेभ्यो नमामीवत्येभ्यः द्राते अम्बसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां आविर्भावो मेषां जना भवतु या ते रुद्रशिवा विश्वाभेषजी शिवा रुद्रस्य भेषजी तयो नो मृडजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षयधीराय प्रपरयामहे मदेम् यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृदिक्षयद्वीराय नमसा विधेमते चञ्चयोश्चमनुराय च पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानोऽर्भकं मानवुक्षन्तमुतमानवक्षितम् मानो वदे पितरं मोदमातरं प्रिया मानस्तनुमो रुद्ररीरिषा मानस्तोकेतनये मानहायशि मानो गोषुमानो अश्वेषु रीरिषा वीरान्मानो रुद्रभामितो वदे अविष्मन्तो नमसा विधेमते आराध्ये गोग्रमुदपूरुषग्ने क्षयद्वीराय सुं नमस्मेते अस्तु रक्षाचनो अधिशदेव ब्रूह्यदाचनः शर्म युक्तच्छद्विपर्काः स्वभिश्रुतं गतसतं युवानं मृगं नभीममुपहत्नुमुग्रम् मृडादिरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्युपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तपरिद्वेषस्य दुर्मतिरगायोः अवद्यरामगवद्यष्टनिष्टमीडस्तोकाय तनयाय मृडया मेडुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधं निदाय कृत्तिं वसान आचर पिनाकं विग्रदागहि विगिरिरविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रदा बाहो तव हेतयः तासामीशानो भगवः पराचीनाकृति सहस्राणि सहस्रो ये रुद्रादिभूम्याम् शेषागुं सहस्रयोजने वधन्मानि तन्मसि अंतरिक्षे भवादि नीलग्रीवाः शितिघण्टाः शर्मा अधक्षमाचराः नीलग्रीवाः शितिघण्टा दिवगं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् ये प्रतिलक्षया अयव्युदयः ये तीर्थानि प्रचरन्ति श्रुकावन्तो निषङ्गिणः ये एतावन्तश्च भूयागुंसश्च दिशो रुद्राभितस्थिरे शेषागुं सहस्रयोजने वधन्मानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे दिवि येषामन्नं वातो वाचमिषभस्तेभ्यो दश प्राचीर्दश दक्षिण दश प्रतीचीर्दशोदीचीर्दशोत्तरेभ्यो नमस्ते नो मृडयन्तु तेजं दिष्णो यश्च नोस्तेष्टितुं मोजं ददामि त्र्यम्बकैयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकविबन्धनान् मध्योन्मध्येयमावृतातु यो रुद्रोऽग्नियोषधीषु यो रुद्रो विश्वाभिवावेश तस्मै रुद्राय नमो अस्तु तमिष्टिः यस्सुगन्मायो विश्वस्य केशदेशस्य यज्ञामहे तौ मनसाय रुद्रं नमो देवनुसुरं दवस्य अयं मे हतयो भगवानयं मे भगवत्तरः अयं मे विवेशोऽयं शिवाभिवर्षणः ये ते सहस्रमयुतं पाशो मृत्यामर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो रुद्राय विष्णवे मृत्युर्मे पाहि
प्राणानां गन्तिरसि रुद्रो माविशान्तकः तेनान्नेनाप्यायस्व सदाशिवो ॐ शान्ति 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 ॐ श्री धर्मेश्वर स्वामिये नमः शिवाष्टोत्तरशतनामावली जपं करिष्ये ॐ शिवाय नमः ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः ॐ कपर्दिने नमः ॐ नीललोहिताय नमः ॐ शङ्कराय नमः ॐ शूलपाणये नमः ॐ कट्वाङ्गिने नमः ॐ विष्णुवल्लभाय नमः ॐ शिपिविष्टाय नमः ॐ अम्बिकानाथाय नमः ॐ श्रीकण्ठाय नमः ॐ भवाय नमः ॐ शर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ श्रीकण्ठाय नमः ॐ शिवप्रियाय नमः ॐ उग्राय नमः ॐ कपालिने नमः ॐ कामारये नमः ॐ अन्धकारसूदनाय नमः ॐ गङ्गाधराय नमः ॐ ललाटाक्षाय नमः ॐ कालकालाय नमः ॐ कृपानिधये नमः ॐ भीमाय नमः ॐ परशुहस्ताय नमः ॐ मृगपाणये नमः ॐ जटाधराय नमः ॐ कैलासवासिने नमः ॐ कवचिने नमः ॐ कठोराय नमः ॐ त्रिपुरान्तकाय नमः ॐ वृषाङ्काय नमः ॐ वृषभारूढाय नमः ॐ भस्मोद्वारितविग्रहाय नमः ॐ सामप्रियाय नमः ॐ स्वरमाय नमः ॐ मनीश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्मने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ अभिषे नमः ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पञ्चवक्त्राय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनाथाय नमः ॐ प्रजापतये नमः ॐ हिरण्यरेतसे नमः ॐ निर्दर्शाय नमः ॐ गिरिशाय नमः ॐ गिरिशाय नमः ॐ अनघाय नमः ॐ भुजङ्गभूषणाय नमः ॐ भर्गाय नमः ॐ गिरिरन्मने नमः ॐ गिरिप्रियाय नमः ॐ कृत्तिवाससे नमः ॐ पुरारातये नमः ॐ भगवते नमः ॐ प्रमदाय नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतनवे नमः ॐ जगद्व्यापिने नमः ॐ जगद्गुरुवे नमः ॐ व्योमकेशाय नमः ॐ महासेनजनकाय नमः ॐ चारुविक्रमाय नमः ॐ रुद्राय नमः ॐ भूतभूतये नमः ॐ स्थाणवे नमः ॐ महिर्बुद्ध्याय नमः ॐ दिगम्बराय नमः ॐ अजाय नमः ॐ शासविमोचकाय नमः ॐ मृडाय नमः ॐ शपतये नमः ॐ देवाय नमः ॐ महादेवाय नमः ॐ अव्ययाय नमः ॐ हरवे नमः ॐ भूषदन्तविदे नमः ॐ विद्याय नमः ॐ दक्षाधराय नमः ॐ हराय नमः ॐ हरेत्रविदे नमः ॐ अव्यक्ताय नमः ॐ सहस्राक्षाय नमः ॐ सहस्रपदे नमः ॐ मोक्षप्रदायाय नमः ॐ अनन्ताय नमः ॐ तारकाय नमः ॐ परमेश्वराय नमः श्री धर्मेश्वर स्वामिये नमः शिवाष्टोत्तरशतनामावली सम्पूर्णम् ग्रहण्येष्टायजते इमां जनतागुं तं गृह्णानीति द्वादश रश्मिरचना भवति द्वादश मासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ध्वै मुञ्जाः ऊर्ध्वमेवावरुन्धे चित्रा नक्षत्रं भवति चित्रं वा एतत्कर्म यदश्वमेध समृद्धैः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय